येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रोत्रार्हन्ति शनैर्गुण्यैर्महर्षिभिरहर्दिमं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वस्मिन् दिने पूर्वस्मिन् अवधौ अस्माभिः अज्जनगमां सनि इति सूत्रविषये ज्ञातमस्ति। तत्र अज्जनगमां सनि इत्यत्र गम् इत्यनेन कस्य ग्रहणम् इति शङ्कायां गमलृगतौ इति धातुः वर्तते। इणोगालुगीणौ गमिर्बोधने सनि च इति सूत्रेण इणधातोः सन्प्रत्ययप्रतः गमादेशो विधीयते। एवम् इण्वदिकः इति अतिदेशात् इक्स्मरणेति धातोरपि सनि गमादेशो विधीयते। कस्येदं ग्रहणं गमिति अज्जनगमां सनीति इति चेत् तत्र व्याख्यातम् अजादेशगमेः इत्युक्तम्। अजः आदेशभूतः यतः यः गमधातुः गम् इति तस्येह ग्रहणम्। एवञ्च गमः गमेः अचः दीर्घः स्यात् सनि इति उक्तम्। अजादेशगमेः अजन्तानां हन्तेः अजादेशगमेश्च दीर्घः स्यात् झलादौ सनि इति उक्तम्। अस्तु, तत्र प्रक्रिया उक्ता अस्ति। जिगमिषति इत्यादौ तत्र परस्मैपदमस्ति इत्यतः गमेरिट् परस्मैपदेषु इत्येवं सनः इडागमो भवति इत्यतः झलादिः सन् न लभ्यते। तस्मात् दीर्घो नास्ति, जिगमिषति अधिजिगमिषति इक्स्मरणे इत्यस्यापि अधिजिगमिषति इति रूपं प्रदर्शितम्। परस्मैपदेषु इत्युक्तेः नेट् कुत्र जिगांस्यते इत्यस्ति। कुत्र उदाहरणम् अस्माभिः प्रदर्शनीयम् इति चेत् इणधातोः सन् प्रत्ययः कर्तरिप्रयोगे तु इणधातोः तद् सनः परस्मैपदविषयत्वं भवति इत्यतः तत्र गमः गमेरिट् परस्मैपदेषु इत्येवम् इडागमः भवति, झलादिः सन् न लभ्यते। अतः किं कर्तव्यं? यदा कर्मणि प्रत्ययश्चिकीर्षितः इत्युक्ते एतुमिच्छति इत्यर्थे जिगमिषति इति रूपं भवति। एतुमिष्यते इति विग्रहः यदा प्रदर्श्यते तदा इणधातोः सन्प्रत्यये कर्मणि तु भावकर्मणोः इति आत्मनेपदमेव भवति इत्यतः तगानयोरभावे इडागमो भवति इत्युक्तं। तगानयोस्तु आत्मनेपदविषये तु तनः इडागमो नास्ति। तस्मात्
अत्र गमादेशे सति गमस इत्यवस्थायाम् इडागमः न भवति, जलादिः सन् लभ्यते, अतः अज्जनगमां सनि। सूत्रार्थः लिखितः अस्ति जलादौ सनि इति। अजादेशगमेः जलादौ सनि परतः दीर्घः स्यात् इति अस्ति। गां स इति जातम्। इदानीम् अभ्यासकार्ये सन्निगोः इति द्वित्वे पूर्वोऽभ्यास इति अभ्याससंज्ञायां गां गां स पूर्वोऽभ्यासः ह्रस्वः इति ह्रस्वे ग गां स इति जाते कुहोश्चुः इति चवर्गादेशे अभ्यासे चर्चा इत्येवं जस्त्वे सन्नितः इति सूत्रेण इत्वे जि इति भवति। जि गां स इत्यस्ति। इदानीमत्र मकारस्य नश्चापदान्तस्य सिलि इत्येवम् अनुस्वारे जिगांस्य इति लब्धं प्रकृतिरूपम्। क्षम्यतां, जिगांस इति लब्धम्। इदानीमेव विग्रहः कथं प्रदर्शितः? गन्तुं न एतुम् इष्यते इति इणधातोः इदं रूपम्, एतुम् इष्यते इति। तस्मात् अत्र कर्मणि लट्लकारः, तस्य स्थाने त इति आत्मनेपदं भवति त इति। ततः सार्वधातुके यक् इत्येवं त्रिंशत् सार्वधातुकसंज्ञायां सार्वधातुके यक् इति सूत्रेण यक् विकरणप्रत्ययो भवति, तस्य आर्धधातुकसंज्ञा वर्तते, अतो लोपः इत्येवं लोपो भवति। जिगांस्य ते इति रूपम्, जिगांस्यते इति रूपं भवति। अनन्तरम् इन्वदिकः इति खलुच्यते। इकः अपि इक्स्मरणे इति धातुः नित्यम् अधिपूर्वः भवति सः, तत्रापि अधीति विशेषः। अधि अन्यत् सर्वं पूर्ववत्, तत्रापि अध्येतुम् इष्यते। अध्येतुम् इत्युक्ते स्मर्तुम् इत्यर्थः। अध्येतुम् इष्यते इति कर्मणि एव विग्रहः प्रदर्शनीयः। अन्यथा तु पूर्वोक्तरीत्या गमादेशे सति परस्मैपदविषयत्वम् अस्ति इत्यतः तत्र सनः इडागमः स्यात्, जलादिस्य न लभ्यते इत्यतः दीर्घस्य नास्ति तत्र अवकाशः। अतः अत्रापि कर्मणि एव प्रत्ययः कर्तव्यः। अध्येतुमिष्यते इत्यर्थे गमादेशे ततः जलादिस्सन् लभ्यते, इडागमो न भवति, जलादिस्सन् लभ्यते, अज्जनगमां सनि इत्येवं दीर्घः जायते। अन्यत् सर्वं प्रक्रिया पूर्ववद् द्रष्टव्या। अधिजिगांस्यते इति ग्रन्थे जलादौ सनि इति दीर्घः, जिगांस्यते अधिजिगांस्यते इति उक्तम्। तत्र सूत्रार्थविलायाम् अजादेशगमेः इति उक्तम्। शुद्धगमेः, गमलधातुः न, अजादेशगमे। अजादेश इत्युक्ते इणधातोः अथवा इकधातोः यदा गमादेशो भवति तस्य इत्यर्थः। तेन किं भवति? यः शुद्धः गम् धातुः अस्ति, पश्यन्तु इदानीं गम् धातुर्वर्तते। गम् धातोः गन्तुम् इष्यते इति कर्मणि विग्रहः प्रदर्श्यते। तदा सन्प्रत्ययो भवति। इच्छायां सन्प्रत्यये सति आत्मनेपदविषयता वर्तते। गमेरिट् परस्मैपदेषु इत्येवम् इडागमः न जायते। एवञ्च जलादिः सन् लभ्यते। तथापि अत्र अज्जनगमां सनि इति दीर्घः न जायते। कुतः? अयं गमुलृगतौ इति धातुः अजादेशगमिः न। तस्मात् अत्र जिगंस्यते इत्येव रूपम्। जिगांस्यते इति नास्ति। इणः स्थाने यः गमादेशः तस्यैव जिगांस्यते इति रूपम् इत्येतत् मनसि धर्तव्यम्। एवञ्च अजादेशगमेः इत्युक्ते शुद्धः यः गमधातुः यत्र जलादिः सन् लभ्यते तादृशं स्थलं प्रदर्शितं प्रत्युदाहरणत्वेन। जलादिः सन् अपेक्षते इत्यतः निमित्तमस्ति, किन्तु अयं गमधातुः अजादेशः न, शुद्धः गमलृगतौ इति धातुः। तत्तु जिगंस्यते।
सन्निगमो हि द्वित्वे अभ्यासकार्ये जिगंस्यते इत्येव रूपम्। एवं सम् उपसर्गपूर्वकः यदा भवति, सम् उपसर्गः यदा भवति, उपसर्गपूर्वकं धातुः सङ्गन्तुम् इच्छति कर्तरि, अत्र सङ्गन्तुम् इच्छति इत्यर्थे कर्तृर्थविवक्षायामेव समो गम्ऋच्छि प्रच्छित् परत्यर्थिश्रुविदिभ्यः इत्येवं गमधातोः आत्मनेपदं भवति इति उच्यते। तस्मात् आत्मनेपदविषयता अस्ति ततः सनः इडागमो न भवति, गमेरिट् परस्मैपदेषु इत्युक्तेः। अतः जलादिः संलभ्यते, तथापि अत्र गमधातोः अजः दीर्घो न भवति। अतः अयमपि शुद्धः गमधातुः, अजादेशः न, अतः दीर्घो नास्ति। अत्रापि सङ्गन्तुम् इष्यते सञ्जिगंस्यते इत्येव रूपं भवति। अग्रे गच्छामः। मया कर्तरिरूपं प्रदर्शनीयं। सङ्गन्तुम् इच्छति इत्यर्थे, गन्तुम् इष्यते इत्युक्ते जिगंस्यते, सङ्गन्तुम् इच्छति इति कर्तरि एव कर्तृर्थविवक्षायामपि आत्मनेपदं भवति अत्र। अतः सञ्जिगंसते इति रूपं भवति। अग्रे गच्छामः। अनन्तरम् इङश्च, तत्र सूत्रक्रमः एव अस्ति खलु। इनो गालुगि नौ गमिरबोधने सनि च इङश्च। सनि च इत्यनेन सनिपरतः इणः गमादेशः विहितः अस्ति। इदानीम् इङश्च इत्यस्ति। इङ् धातोः इङ् अध्ययनेति धातुः अध्येतुमिच्छति, अधीते अधीयाते अधीयते इति भवति रूपं प्राप्नुते आत्मनेपदी एषः। अध्येतुम् इच्छति इति यदा अर्थः विवक्षितः तदा अयमपि नित्यम् अधिपूर्वः। इङ् धातोः अत्र अनुबन्धलोपः, नित्यम् आत्मनेपदार्थमुक्तम्। इङ् धातोः सन् प्रत्ययः। इङश्च इत्यस्ति। इङः इङ् धातोः शनि इति अनुवर्तते, शनि परतः नौ गमिर्बोधने इति गमिः इति अनुवर्तते। एवञ्च शनि परतः इङ धातोः गमिः आदेशः स्यात्। ततश्च किं भवति, गम सा इत्यस्ति, गम सा इत्यस्ति। इदानीम् अध्यनगमां सति इत्यनेन दीर्घो भवति वा परीक्षणीयम्। अयञ्च गम अत्र सन् अस्ति, अनिट् धातुः इति कृत्वा इडागमः न जायते, सनः। जलादिः सन्नपेक्षते, सः अस्ति एव। गमिति अस्ति, सः अजादेशगमिः भवेत्। अजादेशः अस्ति, इङ् धातोः स्थाने गमादेशः विहितः। तस्मादत्र अस्य गमः दीर्घयोग्यता वर्तते। अतः अध्यनगमांसनि इत्येवं दीर्घः जायते। अधिगांस इति जातम्। इदानीं सन्निगोः इति द्वित्वम्। गां गांस पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः, कुहोश्चुः अभ्यासे चर्चा, सन्यतः इति इत्त्वम्। एवं सर्वेषु कार्येषु कृतेषु अभ्यासे जी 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 गां सा सा इत्यस्ति। इदानीम् अनुस्वारस्य किमस्ति, नश्चापदान्तस्य जलि इति अनुस्वारे अधि अधि इति वर्तते। अधिजिगांस इति जातम्। अस्तु कर्तरि एव, यतोहि अत्र सन्नन्तात् आत्मनेपदं भवति। सनः प्रकृतिभूतः यः धातुः इङ् धातुः, तत्र ङित्वमस्ति। अनुदात्तनिमित्त आत्मनेपदम् इत्येवम् आत्मनेपदनिमित्तं वर्तते। तस्मात् अयं धातुः आत्मनेपदी। पूर्ववत् सनः सन्नन्तात् सनः प्रकृतिभूतः धातुः यथा आत्मनेपदी भवति तद्वत् आत्मनेपदं भवति सन्नन्तादपि। तस्मात् अत्रापि आत्मनेपदम्। अधिजिगांसते
इति रूपं भवति। अध्येतुम् इच्छति अधिजिगांसते इति रूपम्। अग्रे गच्छामः। इतः परं द्युतदीप्तौ इति धातुः स्वीक्रियते। द्युतदीप्तौ यत्र पूर्वं मया निवेदितं सर्वे धातवः अत्र न प्रदर्श्यन्ते अथवा सर्वेषां धातूनां प्रक्रिया न उच्यते, अन्यथा दीर्घः भवति, प्रक्रिया दीर्घीभूता भवति। तस्मात् अत्र ये धातवः निर्दिष्टाः सन्ति तेषां प्रक्रिया अस्माभिः ज्ञायते। तदनुसारेण अस्माभिः सर्वे धातवः तदस्माभिः कर्तव्यं। सर्वे धातवः ये सन्ति तेषां सनि किं रूपं भवति इति जिज्ञासया वयं प्रक्रियां तत्र ज्ञातुं शक्नुमः। अस्तु, प्रकृते द्युतदीप्तौ इति धातुः। द्योतितुमिच्छति इत्यस्ति। द्युत् धातुः द्योतितुमिच्छति इत्यर्थे सन् प्रत्ययः धातोः कर्मणः समानकर्तृकात् इच्छायां वा सन् प्रत्ययो भवति। द्युत् स इत्यस्ति। इदानीम् अयं स्टेट् यद्यपि परन्तु द्योतिता इति भवति। अत्र इडागमः भवति आर्धधातुकस्येड्बलादेः इति इडागमः जायते द्युत इस। इदानीम् अत्र पूर्वमेकं सूत्रं पठितं हलन्ताच्च इति। इकोझल् हलन्ताच्च किद्बद्भावविधानाय। तत्र इक्समीपात् हलः परः जलादिः सन्नित्युक्तं। जलादिः नास्ति। यद्यपि इक् वर्तते उकारः, इक् समीपे हल् अस्ति, ततः परः सन् अस्ति, किन्तु जलादित्वं नास्ति। तस्मात् हलन्ताच्च इति किद्वद्भावः अत्र न भवति। तद्विषये एकं सूत्रम् आरभ्यते। इदं सूत्रं प्रासङ्गिकत्वेन पूर्वं किञ्चित् व्याख्यातं मया। अरलो विपधात् हलादे संश्च इति सूत्रम्। अरलो विपधात्, अरलः विपधात् हलादेः सन् च इत्यस्ति। तत्र पूनः क्त्वाच इति सूत्रेण क्त्वा इति स्वीक्रियते इति भाति। एवं क्त्वा प्रत्ययः स्वीक्रियते, चकारेण क्त्वा प्रत्ययः स्वीक्रियते। क्त्वा इत्यस्य यद्यपि कित्वात् स्वयमेव कित्वं वर्तते, ककारस्य कित्वमस्ति, स्वयमेव कित्वं वर्तते, परन्तु इडादिः क्त्वा प्रत्ययः किन्न भवति इति उक्तं, न क्त्वासेट् इति। तत्रापि कित्वं नास्ति। इदानीं किद्वद्भावः अनेन सूत्रेण विधीयते। अरलः सन् इति अस्ति, क्त्वा इति अस्ति खलु, तद्बलात् धातुः इति आक्षिप्यते। धात्परिकारः अत्र नास्ति, धातुः आक्षिप्यते, अन्यथा सन् परकत्वं न लभ्यते खलु इति कृत्वा न उपपद्यते सन्। अतः अनुपपत्या अन्यथा सनः अन्यथा अनुपपत्या धातुः आक्षिप्यते। अरलः इति तस्य विशेषणम्। अतः रलन्तः धातुः, रल् इति प्रत्याहारः। रल् इत्यत्र यकारं वकारं च वर्जयित्वा अन्ये सर्वेपि व्यञ्जनवर्णाः अन्तर्भवन्ति। रलन्तः इति विशेषणं भवति तदन्तविधिः। रलन्ताद्धातोः इति अस्ति। पुनः कीदृशः धातुः चेत् विपधात्। व्यपधात् इत्युक्ते इश्च उश्च वि इत्यस्ति। उश्च इश्च इत्यस्ति वीति। इश्च उश्च इति यु भवेत्। उश्च इश्च वि इति। वि उपधे यस्य, द्विवचनं खलु अस्ति। वि उपधे यस्य सः विपधः धातुः, विपधात् इत्यस्ति।
इकारोकारोपधात् इत्यर्थः। इकारोपधात् रलन्तात्, उकारोपधात् रलन्तात्, रलन्तात् इकारोकारोपधात्। पुनः कीदृशः? हलादिः, हल् आदिः यस्य सः हलादिः, तस्मात् हलादेः, हलादेः परः सन् क्त्वा प्रत्ययः सेडिति नक्त्वा सेडिति सेडित्यपि वर्तते। सेटौ इत्सहितौ सन् क्त्वा प्रत्ययौ इतौ वास्तः। वा इति कुतः स्वीक्रियते? नोपधार्थपान्ताद्वा, नोपधार्थभान्ताद्वा इत्यत्र वा इति वर्तते। तस्मात् इदानीं सूत्रार्थः। हलादेः रलन्तात् इकारोकारोपधात् धातोः परौ क्त्वा सेटौ क्त्वासरौ कितौ वास्तः इति सूत्रार्थः। सूत्रार्थः ज्ञातः। इदानीं महोदय पुनः सूत्रार्थम् एकवारं वक्तुं शक्यते वा? हरि ओम्। आं महोदय। किमपि पृष्टं सूत्रार्थः पुनरुच्यतामिति। आम्। रलो विपदात् धलादेः संश्च इति खलु अस्ति। विपदात् इत्यस्ति, तत्र त्रीणि विशेषणानि वर्तन्ते। धातोः इति आक्षेपात् लभ्यते। धातोः त्रीणि विशेषणानि भवन्ति। अलः इति एकं, विपदात् इति एकं, हलादेः इति अपरम्। हलादेः धातोः अनन्तरं रलन्तात् धातोः, यः हलादिः रलन्तश्च, रल् प्रत्याहारगताः वर्णाः अन्ते भवेयुः। हलादेः रलन्तात् व्युपधात् इति वर्तते। व्युपधात् नाम इकारोपधात् इत्यर्थः। विपधे यस्य सः विपधः, नाम इकारः उकारस्य उभयं उपधा इति न, इकारोपधात् अथवा उकारोपधात्। इकारोकारोपधात् हलादेः रलन्तात् धातोः परौ क्त्वासनौ सेटौ क्त्वासनौ कितौ वास्तः इति सूत्रार्थः। इदानीं प्रकृते कः धातुः वर्तते अस्माकं सविधे? द्युत दीप्तौ इति धातुः वर्तते। अयं सेट् इति उक्तं पूर्वं। किञ्चित् विद्युतः व्यत्ययात् पूर्वं या व्यवस्था, फलकव्यवस्था, सा इदानीं स्थगिता। अस्तु, द्युत इत्यत्र सन् प्रत्यये सति सनः इडागमे अस्ति, द्युत इस। जलादिः सन् नास्ति इत्यतः इको झल् इति किद्वद्भावो न भवति इति उक्तं। तद्विषये इदानीं विकल्पेन किद्वद्भावविधानं क्रियते। सूत्रार्थस्य समन्वयः अत्र कर्तुं शक्यते वा इति पश्यामः। द्युत इति तकारान्तः धातुः, तकारश्च रल् प्रत्याहारे अस्ति। एवञ्च रलन्तः धातुः, हलादिश्च धातुः ज्ञायते। इकारोपधः, उपधायाम् उकारः वर्तते, उकारोपधः धातुः। हलादेः रलन्ता उकारोपधा त्रीण्यपि विशेषणानि अत्र सङ्गच्छन्ते। तस्मात् धातोः अत्र परः इडादिः सन् प्रत्ययः वर्तते। एवं खलु? तस्य इदानीं विकल्पेन कित्वं विधीयते। कित्वे सति किं फलं भवति? गुणादिकं न भवति, गुणो न भवति। इति चेत् गुणनिषेधो भवति। विकल्पेन कित्वं भवति? कित्वपक्षे द्युत् इस सन्निगोः इति द्वित्वम्। इदानीं गुणो नास्ति, सन्निगोः इति द्वित्वं, द्युत् द्युत् स इत्यस्ति। ततः पूर्वं द्युत् द्युत् इस इति जाते अभ्यासस्य सम्प्रसारणं विधायकं सूत्रमस्ति, द्युतिस्वाप्योः सम्प्रसारणम्। द्युतिस्वाप्योः सम्प्रसारणम्
इत्यस्ति। द्युतधातोः अभ्यासस्य सम्प्रसारणं भवति इति उच्यते। इदानीं संयमो यदि द्वित्वे अस्ति अभ्यासः लभ्यते द्युतधातोः तस्य सम्प्रसारणं भवति। अत्र हलादिशेषः इत्यादि कार्यात् पूर्वमेव सम्प्रसारणं तदाश्रयं च कार्यं बलवत् इति नियमेन पूर्वं सम्प्रसारणं प्रवर्तते। सम्प्रसारणयोग्यः वर्णः इणः सम्प्रसारणम् इत्युक्तत्वात् यण् वर्णः अत्र द्युतयकारो वर्तते। तस्य स्थाने सम्प्रसारणे सति दकारः यकारस्य स्थाने इकारः द इ उत इत्यस्ति उकारः अस्ति अनन्तरम्। इदानीं सम्प्रसारणाच्च सम्प्रसारणादचिपरे पूर्वरूपम् एकादेशस्य इत्युक्तम्। अतः सम्प्रसारण इकारात् अचि उकारे परे पूर्वरूपम् एकादेशो भवति उभयोः स्थाने। पूर्वरूपम् उकारः तस्मात् द उ पूर्वरूपम् इकारः द इ त इत्यस्ति। इदानीं फलादिशेषः दि इति लब्धम्। दि द्युत् इसा इत्यस्ति। दिद्युतिषा ततः इणः परत्वात् सनः सकारस्य शत्वं दिद्युतिषा दिद्युतिषते इति वक्तव्यं। यतोहि द्युतदीप्तौ इति धातुः आत्मनेपदी द्योतते द्योतेते द्योतन्ते इति। तस्मात् पूर्ववत् सनः इत्येवं सन्नन्तादपि आत्मनेपदं भवति। दिद्युतिषते इति रूपं भवति। एतत् इडागम किद्वद्भावपक्षे इडागमस्तु नित्यं भवति। कित्वा भावपक्षे द्युत् इसा इत्यस्ति तदा गुणः जायते। गुणः भवति द्योत् इसा अथवा द्युत् द्युत् इसा उत्तरखण्डे गुणः भवति। अभ्यासकार्यम् अभ्यासस्य सम्प्रसारणं तु भवत्येव। द्युतिस्वाप्यो सम्प्रसारणम् इत्युक्तत्वात् पूर्ववत् दि इति भवति अभ्यासकार्ये कृते। दि द्योत् इसा दिद्योतिसा इणः परत्वात् शत्वं दिद्योतिषते इति रूपम्। दिद्युतिषते दिद्योतिषते इति रूपद्वयम् अत्र भवति। तत्र अनन्तरम् अस्ति द्वितीयः धातुः रुचदीप्तौ अभिप्रीतौ च इति धातुर्वर्तते। रोचितुमिच्छति इत्यर्थः। अत्रापि अयमपि धातुः सेट्। रुचधातोः सन् प्रत्यये रुचिस इत्यवस्थायाम् इडागमे सति सनः आर्धधातुकत्वात् आर्धधातुकस्य बलादेः इत्येवम् इडागमे सति रुच इस इत्यस्ति। अयमपि धातुः इदानीम् इक् वर्तते धातु परन्तु इक् समीपाद्धरः प्रः जलादिस्सन् न लभ्यते इत्यतः किद्वद्भावः न भवति। अतः रलो विपदः धलादेः संस्या इति सूत्रेण सनः किद्वद्भावः विधीयते। अयमपि हलादिः रलन्तः अस्ति इडादिः सन् प्रत्ययः अस्ति तस्मात् विपदः अस्ति अतः किद्वद्भावः सनः विकल्पेन भवति। कित्वा अभावपक्षे पश्यामः। रुच इसा रुचरुचु इसा रुरुचिसा कोऽपि विशेषो नास्ति गुणो न भवति इत्येव। रुरुचिषते रोचते इति आत्मनेपदी तस्मात् सन्नन्तात् आत्मनेपदं भवति रुरुचिषते इति रूपम्। कित्वा भावपक्षे गुणस्तु जायते रुरोचिषते इति रूपं भवति इति विशेषः। अनन्तरं ग्रन्थे लिख अक्षरविन्यासे धातुः प्रदर्शितो वर्तते। प्रसिद्धः अयं धातुः लिख अक्षरविन्यासे। लेखितुमिच्छति लेखितुमिच्छति केचन अस्य पुटादित्वम् इच्छन्ति लिखितुम् इति कथयन्ति मतान्तरं भवतु। लेखितुमिच्छति इत्यर्थे लिखधातोः
सन् प्रत्ययो भवति। अयं सेट् धातुः इति कृत्वा सनः इडागमः जायते। ततः लिख इस इत्यवस्थायाम् अत्रापि जलादिः सन्दलभ्यते इत्यतः हलन्ताच्चेति सूत्रेण कित्वं न भवति। किन्तु रलो विपदात् धलादेः संस्या इति किद्वद्भावः विकल्पेन भवति। कित्वा भावपक्षे गुणो नास्ति। नास्ति चेत् लिख इसा द्वित्वे सति लिख लिख इसा लिलिखिसा लिलेखिषते इति नास्ति लिलिखिषति परस्मैपदेन धातुः लिलिखिषति इति रूपम्। कित्वा भावपक्षे तु उत्तरखण्डे गुणस्य श्रवणम् अस्ति। लिलेखिषति लिलिखिषति लिलेखिषति इति रूपम्। अनन्तरं दलप्रयोजनमुच्यते। रलः किं दिदे विशति। रल प्रत्याहारे व्यञ्जनद्वयं नास्ति। यकारः वकारश्च नास्ति। अन्ये सर्वेपि व्यञ्जनवर्णाः रल प्रत्याहारे सन्ति। दिवो क्रीडादिषु अर्थेषु वर्तते। देवितुम् इच्छति इत्यर्थे दिवधातोः सम्प्रत्ये अयोपि सेट् इडागमे कृते दिव इष इति जाते। यद्यपि इकारोपधत्वं वर्तते, अलादित्वं वर्तते, इडादिः सम्प्रत्ययः वर्तते, किन्तु रलन्तत्वं नास्ति। अयं वकारः रल् प्रत्याहारे नान्तरं भवति। तस्मात् सनः कित्वं नास्ति। अतः नित्यं गुणः जायते। दिदे विशति देवितुमिच्छति दिदे विशति इति रूपम्। दिदे विशति। अनन्तरं विपधात् किम् इत्यस्ति। विपधात् विपधात् नाम इकारोकारोपधात् इत्युक्तम्। इकारोकारोपधादेव धातोः परः इडादिः सन् कित् भवति इति उक्तम्। वृतु वर्तने इति धातुः। वर्तते वर्तेते वर्तन्ते इत्यस्य आत्मनेपदी अयं सेट् वृत् धातोः सन् प्रत्यये वर्तितुम् इच्छति इत्यर्थे सन् प्रत्यये वृत् स इत्यस्ति। इदानीम् आर्धात्वस्य इडाग्ने वृत् इस इति जाते। वृत् इस इत्यस्ति। यद्यपि अलादिः धातुः रलन्तः अग्रे इडादिः सम्प्रत्ययः अस्ति एतत् सर्वम् अस्ति चेदपि उपधायाम् इकारो वा उकारो वा नास्ति इत्यतः कित्वविकल्पः नास्ति। अतः गुणः भवति नित्यम्। वृत् वृत् इस इत्यवस्थायां पूर्वोऽभ्यासे अभ्याससंज्ञायां वृदिति अकारादेशात् वर्त् वृत् इस अलादिशेषः इति सर्वलोपे व इति अवशिष्यते। आदिः अवशिष्यते। सन्नितः इत्येवम् इत्वे वि वृत् इस। इदानीं गुणः कित्वं नास्ति खलु। तस्मात् गुणः भवति। वर्त् गुणः ऋकारस्य गुणः अर्। वर्त् वि वर्त् इस विवर्तिष षत्वे विवर्तिष विवर्तिषते। पूर्ववत्सनः इति आत्मनेपदत्वं विवर्तिषते। अलादेः किम् इत्यस्ति। अत्र प्रक्रियायां कश्चन विचारो वर्तते। अलादेः किम् अजातिः धातुः भवति चेत् रलन्तः अस्ति चेदपि उपधायाम् इकारो वा उकारो वा अस्ति चेदपि हलादित्वं नास्ति चेत् इडादेः सनः कित्वं न भवति। का इष धातुः इष इच्छायाम् इति धातुः वर्तते। इष धातुः रलन्तः वर्तते। उपधायाम् इकारो वर्तते। तत्र इडागमः जायते। एषिता एष विकल्पेन भवति इडागमः। परन्तु इत्यदा भवति तदा इष इष इत्यस्ति। अनेन सूत्रेण किद्वद्भावः न भवति। किद्वद्भावः नास्ति चेत् अभ्यासकार्ये इत्युक्ते किं कर्तव्यम् अत्र
द्वित्वं क्रियते सन्यतः सन्नन्तस्य यङन्तस्य द्वित्वं स्यात् ईषु ईश इत्यवस्थायाम् अयम् अजादिर्धातुः इत्यतः अजादेर्द्वितीयस्य इति सूत्रस्य उपस्थितिर्भवति सन्नन्तस्य यङन्तस्य प्रथमस्य एकाचः द्वेस्तः आदिभूतादिजः परस्य तु द्वितीयस्य इति खलु वर्तते आहत्य त्रयः अचः वर्तन्ते इष् इति प्रथमः एकात् शिस् इति द्वितीयः एकात् स इति तृतीयः एकात् त्रयः एकाचो वर्तन्ते अजादे द्वितीयस्य इत्येवं द्वितीयस्य एकाचः द्वित्वं भवति द्वितीयः एकाचः शिस् इति एवञ्च ई शिस् शिस् आ इत्यस्ति सनः अकारस्य द्वित्वभागित्वं नास्ति सकारस्य शिस् इषधातोः शकारः इडागमः सनः सकारः एतत् त्रयं त्रितयं मेलयित्वा शिस् इति भवति सः द्वितीयः एकाच् भवति तस्य द्वित्वं भवति एवञ्च ई शिस् शिस् आ इत्यस्ति इदानीं तत्र यस्य द्वित्वं क्रियते विरुक्तं रूपं यद्भवति तस्यैव अभ्याससंज्ञा भवति अतः शिस् प्रथमस्य शिस् इत्यस्य अभ्याससंज्ञा तत्र हलादिशेषः इत्येवम् आदिः शिष्यते शिस् इत्यत्र शी इति शिष्यते सकारः निवर्तते एवञ्च किं जातम् ई शी शिस इत्यस्ति ईशी शीस उत्तरखण्डे शिस् शिस इति अस्ति खलु उत्तरखण्डे इदानीं पूर्वं किञ्चित् कार्यं कर्तव्यम् अत्र गुणः पूर्वं कर्तव्यः चित्वं नास्ति खलु अन्यथा इदानीं सार्धार्धार्धः इति उगन्तलघूपदस्य इति गुणस्य प्राप्तिः न स्यात् अतः पूर्वमेव गुणः कर्तव्यः ईश इस इत्यवस्थायां उगन्ते इति गुणः हलादिशेषः ह्रस्वः ए शि शीस इत्यस्ति एषि शीस एकः द्वौ धातोः अवयवौ एकः सन् प्रत्ययस्य अवयवः आहत्य त्रयः मूर्धन्यषकाराः श्रूयन्ते एषि शीश लटि तिपि शपि पररूपे एषि शिशति इति रूपं भवति रूपसिद्धिस्तु जायते कश्चन विचारो वर्तते तत्र मया प्रक्रिया प्रदर्शनावसरे सर्वत्र किमुच्यते द्वित्वे कर्तव्ये किमपि कार्यमस्ति तन्न भवति निर्वचने च इत्यादि वर्तते खलु अत्र इदानीं मया पूर्वम् उगन्तलघूपदस्य इत्येवं गुणः प्रदर्शितः किं कारणम् अस्ति यत्र कारणम् ईश धातोः सन् प्रत्यये इडाग्ने ईशु इस इत्यवस्थायाम् उगन्तलघूपदस्य च इत्येवं गुणः उदायाः गुणो भवति खलु अनेन सन्निगो हि द्वित्वं प्राप्तम् उगन्तलघूपदस्य इत्येवं उदायाः गुणः अपि प्राप्तः कार्यद्वयं प्राप्तः किं कार्यं तावत् भवति इति चिन्तनीयम् द्वित्वं षष्ठाध्यायस्य प्रथमपादे वर्तते गुणः सप्तमाध्यायस्य तृतीयपादे वर्तते अतः परत्वात् गुणः इति वक्तव्यम् किन्तु अत्र एषा स्थितिर्वर्तते गुणः पूर्वं क्रियते चेत् अनन्तरं द्वित्वं कर्तुं शक्यते गुणः न क्रियते चेदपि द्वित्वं कर्तुं शक्यते यतोहि सन्नन्तत्वं न हीयते खलु गुणे कृते अकृते च सन्नन्तत्वं भवत्येव इत्यतः सन्निगो हि द्वित्वं भवत्येव अतः कृताकृतप्रसङ्गि नित्यम् इति उक्तम् अतः परमपि गुणं बाधित्वा नित्यत्वात् निर्वचनं प्राप्तम् नित्यत्वात् निर्वचनं प्राप्तम् यतः गुणस्तु अनित्यः अनित्यः निर्वचने कृते न प्रवृत्तिमर्हति अकृते निर्वचने भवति कृते निर्वचने
गुणः न भवति। कुतः? ईश इस् इत्यत्र शिस् इत्यस्य द्वित्वे शिस् शिसा इति खलु अस्ति। शिस् शिसा तत्र ईशा इति प्रत्ययभागः खलु। ततः पूर्वभागस्य अस्माभिः इदानीं लघुपदगुणः कर्तव्यः। लघुपदत्वं नास्ति, अतः गुणः न प्रवर्तते। तस्मात् कृताकृतप्रसङ्गनित्यं तद्भिन्नम् अनित्यम् इति खलु उक्तं। गुणः अनित्यः, निर्वचनं नित्यं। नित्यत्वात् निर्वचनमेव प्राप्यते। अतः निर्वचनं पूर्वं भवति चेत् इदं न भवति रूपं। मया तु इदानीं पुगन्तलघुपदस्य इति कार्यं पूर्वं कृत्वा अनन्तरं निर्वचनं कृतं। तत् कथम् इति चेत् उपधाकार्यं यदि नित्यत्वात् निर्वचनं भवति इति उक्तम्। उपधाकार्यं फलवत् निर्वचनात् प्राक् भवति। उपधाकार्यं विदित्वात् प्राक् भवति प्रबलम्। तत्र लिखितम् इह नित्यमपि चित्तं गुणेन बाध्यते। गुणः यद्यपि अनित्यः तथापि गुण एव भवति, निर्वचनं प्रबाध्य। तत् कथम् इति चेत् ज्ञापकवशात् एवं स्वीक्रियते। किं ज्ञापकम्? द्वित्वात् प्राक् गुणः भवति इति उच्यते। तत्र ओण्ड्र अपनयने इति धातु ओण्ड्र इत्यस्ति। ओणति इति रूपम् ओण्ड्र इति खलु वर्तते। ऋकारस्य इत्संज्ञा वर्तते। तत्र किञ्चित् फलके विलिख्य प्रदर्शयामि। तस्य सम्बन्धः उच्यते इदानीम्। ओण् इति धातुः। तत्र ओणयति इति न्यर्था विच्छन्ति अस्ति। शुद्धे ओणति। प्रेरणार्थे ओणयति इति रूपं भवति। ओणयति। तत्र लुङ्लकारे ओण् लुङ्लकारः निष्पत्त्यः अस्ति। यन्तावत् लुङ्लकारः क्रियते। तस्य इदानीं लुङ्लकारे तस्य स्थाने प्रत्ययः तस्य एकारूपः सिद्धम् इत्यनेन उच्यते। तुलित्यस्ति। अतः श्रीरुपि चिलित् प्रत्ययः चिलेः स्थाने चिल् भवति। निश्चित् दृष्टुभ्य कर्तरि चल् चल् इत्यत्र इदानीं नौचैपधारः हस्तः इति हस्तपुत्रः। नौचैपधारः हस्तः इति हस्तपुत्रः। अनन्तरं द्वित्वमपि प्राप्तं। चलि इति द्वित्वम्। अत्र नौचैपधारः हस्तः इति हस्तत्वे प्राप्ते अत्र उपधा न भवति इति तदित्करणं नाप्नोति शास्त्रविदाम् इत्यस्य नाप्नोति शास्त्रविदाम्। रुदितः धातुः चलिपरे नौ चलिपरे नौ रुदितः धातुः उपधारः भवति इति उच्यते। एवञ्च अत्र उपधाहस्तु माहु नौचन्युपधारः इति प्राप्तः उपधाहस्तु माहु इत्येतदर्थं रुदितः अस्ति। यदि उपधारः अत्र पश्यन्तु द्वित्वे गुणे क्षम्यताम् उपधाहस्ते कृते अकृते च भवत्येव। अतः नित्यत्वात् द्वित्वं भवति इति यदि उच्यते तर्हि पूर्वमेव द्वित्वम्।
पूर्वमेव द्वित्वं क्रियते ओण् ओण् इत्यस्ति द्वित्वं नित्यं भवति चेत् पूर्वमेव द्वित्वं क्रियते इदानीं पश्यन्तु इ आत् इत्यस्ति पूर्वोऽभ्यासः निश्चयः हस्तः अतः उ अनिश्चयः ह्रस्वः उ ओण् इत्यस्ति अत्र अभ्यासवर्णयित्वेति वङ्गादेषु ओण् किमुच्यते तदपि भवति अत्र द्वित्वं यदि क्रियते तर्हि पूर्वोऽभ्यासः अननिश्चयः ह्रस्वः इति उ ओण् इति जायते आडजादिनां पाठश्च पाठश्च यदि वृद्धिः भवति मा भवान् इति योजयामः अभ्यासे किं कार्यं भवति न ज्ञायते मा भवान् इति योजयामः मा भवान् पुनः इति स्यात् पूर्वं पूर्वं ह्रस्वः क्रियते चेत् पूर्वं ह्रस्वः क्रियते पुनः इति भवति अतः भवति तदपि प्रदर्शयामि ओण् इ अत् इत्यवस्थाय ह्रस्वः पूर्वं क्रियते चेत् नो चेत् तथा ह्रस्वः प्राप्तः ह्रस्वः क्रियते चेत् उणिति जायते उणिति जायते इदानीं द्वित्वम् उण् उण् आदौ सिद्धवत्कृत्य अनन्तरं विचारार्थं गच्छामि उण् उण् इ अत् तथा सति उणिनः इति स्यात् मा भवान् उणिनत् इति रूपं स्यात् ओणिनत् इति रूपम् इष्टं खलु मा भवान् क्षम्यतां उण् इत्यस्य भवति केनापि प्रश्नः नामतः अत्र ओण् इ इत्यस्य आचार्यः द्वितीयस्य इति द्वितीयस्य एकाचः द्वित्वं भवति इति वक्तव्यं तदा किं स्यात् पूर्वमेव उण् इति अस्ति तदा नी इति शब्दस्य द्वित्वं वर्तते आचार्यः द्वितीयस्य तदा ओ नी इ नी आत् इति जायते इदानीं निरोधः क्रियते चेत् ऊनि न मा भवान् इति वदति मा भवान् उनिदम् इति स्यात् अतः इदं रूपम् अनिष्टम् तस्मात् उपधाहस्तस्य प्राप्तस्य निषेधार्थं नाल्लोपि शास्त्रविदाम् इति निषेधो यथा स्यात् इति अवदितं अवदिक्रियते चेत् नाल्लोपि शास्त्रविदाम् इति निषेधो भवति इत्यतः उपधाहस्तः भवति अतः अतः ओण् इ अत् इत्यवस्था निशब्दस्य द्वित्वे ओ नी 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 इत्यत्र इकारस्य वेदनीति निरोधः आत् निरोधे सति ओण् मा भवान् ओणित् औण्यत् इति रूपं मा भवान् ओणित् इति इष्टम् एतद् रूपसिद्धिः ज्ञायते मया किञ्चित् यथा उक्तम् आदौ ओण् धातोः मेलितात् लुङ् लकारे तिष्ठति इकाररूपे ओण् इ आत् चृनि चृनेः चृङ् प्रत्ययः ओण् इ आत् इत्यवस्थायां नौचन्यपदायाः ह्रस्वः इत्येवं ह्रस्वत्वं प्राप्तं तस्य निषेधः अस्ति नात्रोपि शास्त्रविदाम् इति निषेधो वर्तते ततः ओण् इ आत् इत्यवस्थायां
चेयि इति द्वितीयस्य एकाचः द्वित्वं भवति। द्वितीयस्य एकाचः निषद्धस्य द्वित्वम् ओ नी नी आद् इति जाते उत्तरखण्डे इकारस्य लोपः भवति नेर् इति अनिडागमः क्रियते नेर् लोपः इकारस्य लोपे अस्ति ओ नी नु आद् ओणिनत् इति रूपं भवति मा भवान् ओणिनत् मा भवान् नाम चेत् आडजातीनाम् आडस्थैर्यं कृतौ औणिनत् इति रूपं भवति। तदुत्करणं न क्रियते चेत् तर्हि उपधाहस्ते अस्ति ओण इ अन् इति जायते तदा निषद्धस्य ओणिनत् इति अनिष्टं भवति। तस्मात् तदुत्करणं कथम् एतावत् ज्ञातम्। इदानीं पूर्वं विचारः कर्तव्यः अस्ति खलु द्वित्वं प्राप्तुम् उपधाकार्यं प्राप्तुं नौचेयुपधायाः सन्ति हस्तं प्राप्तुं तदा उपधाकार्यात् नित्यं भवति निर्वचनं द्वित्वं नित्यत्वात् निर्वचनं भवति चेत् ओण् इति अस्ति ओण् इदानीं नित्यत्वादेव निर्वचनं भवति अत्र तु अनुदित्करणं नास्ति इति चिन्तयामः ओण् इत्येव अस्ति अनुदित्करणं नास्ति इति चिन्तयामः ओण् इ आ इत्यवस्थाय चेति द्वित्वं कर्तव्यम् नौचिन्तिपदाय ह्रस्वः इति चेत् ह्रस्वे कृते अकृते च उपधाकार्ये ह्रस्वे कृते अकृते च द्वित्वं भवत्येव इत्यतः द्वित्वं नित्यं नित्यत्वात् पूर्वं द्वित्वं क्रियते चेत् ओ द्वितीय एकाकारस्य द्वित्वं नी नी आ इति जायते। इदानीं पूर्वाभ्यासः इति अभ्यासः ह्रस्वः नौचिन्तिपदाय ह्रस्वः प्राप्तिः नास्ति। नित्यत्वात् पूर्वं द्वित्वं क्रियते चेत् नौचिन्तिपदा द्वित्वे कृते नौचिन्तिपदाय ह्रस्वस्य प्राप्तिः नास्ति खलु रूपं तु सिद्ध्यति इष्टं रूपं सिद्ध्यति प्रेमेति विलोपः ओ मा भवान् ओ नी न इदमेव रूपम् इष्टम् इदं रूपं तु सिद्ध्यति। तर्हि नामरूपशास्त्रविधानं निषेधं प्रवर्तताम् इत्यतः अनुदित्करणं कृतं खलु तद् अनुदित्करणं व्यर्थं अनुदित्करणं विनैव अस्माभिः ओणिनत् इति मुखं सम्पाद्यते तदापि ओण् इति पठति भगवान् पाणिनिः अनुदित्करणस्य किं फलम् इति चेत् अनुदित्करणस्य इदमेव फलं नौचिन्तिपदायाः ह्रस्वनिषेधः भवति परन्तु इदानीं फलं नास्ति व्यर्थेषु ज्ञापयति ज्ञापयति उपधाकार्यं द्वित्वात् फलम् इति ज्ञापयति तस्मादिस्तु नित्यत्वात् द्वित्वं भवति इति खलु आश्रितं द्वित्वापेक्षया उपधाकार्यं खलु द्वित्वस्य नित्यत्वे उपधाकार्यमेव अनित्यम् उपधाकार्यं यदस्ति द्वित्वापेक्षया तदेव प्रबलम् इति अनेन ज्ञापयति। एवं ज्ञातकार्यं सत्यम् अनुदित्करणं नास्ति चेत् प्रकृते नौचिन्तिपदायाः ह्रस्वः इति ह्रस्वत्वे कृते रूपं किं स्यात् उण इति जाते उणिनत् इति मा भवान् उणिनत् इति अनिष्टमस्ति तस्मात् अनुदित्करणं स्वांशे चरितार्थं भवति नात्रोपि शास्त्रविदितां चेत् आदौ उपधाहस्तः प्राप्तं प्रबलं तदेव उपधाकार्यं प्रबलम् इति उक्तम् आदौ ह्रस्वत्वं प्राप्तं नात्रोपि शास्त्रविदितां निषेधः विशेषे स्थिति इदानीम् ओण् इति निषेधस्य द्वित्वं मा भवान् ओणिनत् इति इष्टं तेन अत्र अस्मिन् स्तरे अस्ति अन्यत्र किं प्रयोजनम् इति चेत् अस्माकं प्रकृतमुदाहरणम् एषि शिशति इत्यत्र उदाहरणम् यद् मया पूर्वम् उपधाकार्यं प्रबलम् इति खलु तस्मात् पुगन्धरूपस्य इत्येवं गुणः पुगन्धः अतः द्वित्वम् अतः एषि गति इति रूपं भवति इति उक्तम्। प्रायः भवन्तं वा भवान् विज्ञायते छात्राः कृपया कथयन्तु
यदि न ज्ञायते सुहृद्भोक्ता पुनः अतिरिच्य ज्ञायते आचार्य। ज्ञायते वा? आम्। एवं। तर्हि प्रकृते इदं ज्ञानं कोणेः रतिकरणेन उपधाकार्यं प्रबलम् इति कथम्? उपधाकार्यं नाम उपधाहस्तत्वम् इति अस्ति। कोणेः रतिकरणेन ज्ञाप्यमेव ज्ञाप्यते इति अस्ति। कोणेः रतिकरणेन किं ज्ञाप्यते? उपधाहस्तः विद्वावीक्षया प्रबलः इति ज्ञायते। येषिषति इत्यत्र उपधाहस्तः नास्ति खलु, मुखं करोमि इति उपधागुणः। तर्हि कथम् अत्र तज्ज्ञातुम् आश्रित्य पूर्वं गुणः क्रियते चेत् सामान्यापेक्षं ज्ञातम् उपधाहस्तत्वमेव न, उपधाकार्यमात्रमेव प्रबलम् इति बोध्यते। सामान्यापेक्षं ज्ञातम् विशेषापेक्षं ज्ञातम् इति आसीत्, वेदानि आसीत् लक्ष्यानुसारं प्रकृते सामान्यापेक्षं ज्ञातम् इति आश्रित्य उपधायाः तानि पदार्थान् छिन्दन्ति यत् कार्यं तत्सर्वं कार्यं प्रबलम् इति आसीत्। अतः उगन्तनुभूतस्येति गुणः द्वित्वापेक्षया प्रबलः इति उक्त्वा पूर्वम् इषिधातुः सम्प्रत्ये सति पूर्वं गुणः कृतः। ईश ईशा इत्यवस्थायां पूर्वं गुणे सति एष ईशा ततः द्वित्वं षित् शब्दस्य एष इषति इति सिद्धम्। समयस्य व्याख्यानात् विलम्बिते कोऽपि संशयः अस्ति चेत् प्रश्नः अस्ति चेत् प्रष्टुमर्हसि। आचार्य, एकः प्रश्नः अस्ति। अत्र अधिजिगांसतेति रूपसिद्धौ अधिपूर्वकात् इङ् धातुः अस्ति। अधि इ सन् इत्यवस्थायां धातुपसर्गयोः कार्यमन्तरगम् इति कृत्वा आदौ एव दीर्घः कुतो न भवति तत्र अधिजिगांसते इत्यत्र? परन्तु धातुपसर्गयोः कार्यमन्तर्गम् इति अत्र नाशयति, यतोहि पूर्वं धातुः साधनेन युज्यते। धातुपसर्गयोः कार्यमन्तर्गम् इत्यस्य को अभिप्रायः? पूर्वं धातुः साधनेन युज्यते, धातोः साधनसम्बन्धोत्तरं पूर्वं धातुः उपसर्गेण युज्यते। कार्यान्तरापेक्षया तस्य अन्तर्गतम् विधीयते। यतोहि एवं वर्तते, पूर्वं धातुः उपसर्गेण युज्यते वा अथवा पूर्वं धातुः साधनेन युज्यते वा? दर्शनद्वयम् इति केन मन्यते। पूर्वं धातुः उपसर्गेण युज्यते, महान् विचारः संक्षिप्तं उच्यते। पूर्वं धातुः उपसर्गेण युज्यते, पश्चात् साधने इति एकं दर्शनम्। पूर्वं धातुः साधनेन युज्यते, पश्चात् उपसर्गेण इति अपरं दर्शनम् इति केन मन्यते। किन्तु तन्नैमिषम् इति आदेशे खण्डितम्। शुक्लाम्बुवः इति भाष्यम् आश्रित्य आदेशेन खण्डितं। पूर्वं धातुः साधनेन युज्यते इत्येव युक्तमिति। यतोहि धातुः धातुत्वमेव साधनमूलकप्रत्ययोत्पत्त्यनन्तरं भवति। तावत्पर्यन्तं क्रियावाचकत्वं स्पष्टतया विज्ञायते इत्यतः धातुत्वमेव न भवति। यदि भूवादीय धातुः क्रियावाचको धातुवादयः धातुसंज्ञाभिः इति उच्यते, परन्तु क्रियावाचकम् आश्रित्य धातुसंज्ञा भवति इति वक्तव्यं भवति। तस्मात् साधनमूलकप्रत्ययः कथम् उत्पद्येते, ततः परमेव कार्यान्तरापेक्षया साधनसम्बन्धोत्तरं बहिर्भूतकार्यापेक्षया उपसर्गनिमित्तकं कार्यं भवति इति उच्यते। अयं सिद्धान्तः। आम्, ज्ञातम् आचार्य। तत्र एतद्विषये इदानीं प्रक्रिया अपेक्षिता। क्लेशः सन्देहः यदि स्यात् तर्हि पुनरपि कथयिष्यामि। एकवारं चिन्तनं कुर्वन्तु, यदि ज्ञातमिति निष्पन्नाः भवन्तः इति मन्ये। क्लेशो न स्यात्, तथापि केषाञ्चित् क्लेशः यद्यस्ति तर्हि अवश्यं सन्देहसम्भाव्यते प्रश्नाः पृच्छन्तु, कथयिष्यामि। श्वः पश्यामः।